अस्ति अस्ति वयम् वयम् सर्वे सर्वे भारतीया भारतीया परस्परम् परस्परम् भ्रातः भ्रातः भगिन्यश्च भगिनश्च अस्माकम् अस्माकम् देशः देशः प्रारुद्धो प्रारुद्धो प्रिया प्रिया अस्ति अस्ति अस्य अस्य समृद्धो समृद्धो विविधः विविधः संस्कृतो संस्कृतो च च अस्माकम् अस्माकम् सगर्व सगर्व अस्ति अस्ति वयम् वयम् अस्य अस्य श्लोक्यः श्लोक्यः आदिकारिणा आदिकारिणा भवन्तु भवन्तु सदा सदा प्रयत्नम् प्रयत्नम् करिष्यामः करिष्यामः वयम् च वयम् च माता माता पितरौ शिक्षकाणां शिक्षकाणां गुरु गुरु जनानां जनानां च च आदरम् आदरम् करिष्यामः करिष्यामः तथा तथा सर्वे सर्वे सः सः शिष्टतया शिष्टतया व्यवहारम् व्यवहारम् करिष्यामः करिष्यामः वयम् वयम् स्वदेशम् स्वदेशम् तथा तथा देशवासिनम् देशवासिनम् प्रति प्रति कृतज्ञतया कृतज्ञतया वर्तितुम् वर्तितुम् प्रतिज्ञां प्रतिज्ञां कुर्मः कुर्मः तेषां तेषां कल्याणे कल्याणे चैव चैव अस्माकम् अस्माकम् सुखम् सुखम् निहितम् निहितम् अस्ति अस्ति जय भारतम् जय भारतम् जय भारतम् जय भारतम्।